मंगला कला कदंब मंजरी रस प्रवाह माधुरी विजृंभणा मधुव्रतम स्मरांतकम पुरांतकम भवांतकम मखांतकम गजांत कांध कांतकम तमंत कांतकम भजे। रस प्रवाह माधुरीं भजन्तः प्रियाः वार्तावली वीक्षकाः नमस्काराः। वार्तावली इति कार्यक्रमस्य कलाविशिष्टे एतस्मिन् सौन्दर्यरसबोधख्यापके अंके भवतां समेषाम् अपि सुहृद्दर्शकानां सुमधुरं स्वागतं समाचरामि। अयम् अस्मि मुकुलः द्विवेदी। मया च अस्ति मदीया सहयोगिनी लता वसिष्ठः। मुकुल विविध विद्या संपन्ने संस्कृत शास्त्रे चतुःषष्टि कलानामपि सविस्तरं वर्णनं मानव जीवने कलायाः अत्यधिकं महत्त्वमेव द्योतयति। निश्चयेन कलानुशंसाद्योतके संस्कृत वाङ्मये साहित्य संगीत कलादिभिः विहीनः मानवः पशुवत् अस्ति परिकीर्तितः इति सर्वेपि वयं जानीमः। अस्तु, साहित्यशास्त्रे कथं कला, काः तावत् कलाः, किं च एतस्य जीवने महत्त्वम् इति सर्वम् अद्य दर्शकानां समक्षं सविस्तरम् उपस्थापयामः। नूनं हि तथा कुर्मः। ततः परं कार्यक्रमारम्भे यथाक्रमं सुभाषितं प्रकाशयामः। जयेत् कदर्यं दानेन सत्येनानृतवादिनं क्षमया क्रूरं कर्माण मसाधुं साधुना जयेत्। दान से कंजूस को, सत्य से झूठ बोलने वाले को, क्षमा से क्रूर कर्म करने वाले को तथा सज्जनता से दुर्जन को जीतना चाहिए। A miser should be conquered by charity, a liar by truth, a cruel person by forgiveness, and a wicked person by gentlemanliness. सुभाषिते सुष्ठु निर्दिष्टस्य व्यवहारिक संदेशस्य आश्रयणेन समाजे कश्चन अपि साधुत्वं प्राप्तुं समर्हः। समीचीनम्। उक्तोपदेशानाम् आश्रयेण पुरस्सरं समाजे प्रत्यहानि समाचरिताः भवन्ति साधुत्व प्रबोधकाः विविधाः कार्यकलापाः। एतासामेव विविध कार्यकलापानां संकलनपरः अस्ति अस्माकम् अग्रिमः प्रवाहि वार्ता प्रभागः। प्रधानमंत्री नरेंद्र मोदी दृश्यश्रव्य प्रणालिकया विभिन्नेषु प्राशासनिक विभागेषु संस्थानेषु च चितेभ्यः नवनियुक्तेभ्यः भूयोऽपि 51 युवभ्यः नियुक्तिपत्राणि प्रदत्तवान्। अथ कार्यक्रमे उपस्थितं जनसमूहमपि सम्बोधितवान्। वृत्त्यवसर सर्जनाय उच्च प्राथमिकता प्रदानमुद्दिश्य प्रधानमन्त्रिणः प्रतिबद्धतायाः अन्तर्गतं 15 वृत्त्यवसर मेलाः देशस्य 47 स्थानेषु आयोजितं गताः। प्रधानमंत्री नरेंद्र मोदी बिहार राज्यस्य मधुबनी स्थले राष्ट्रिय पंचायती राज दिवसावसरे आयोजिते कार्यक्रमे सहभागितां कृतवान्। अत्र प्रधानमंत्री उत्कृष्ट प्रदर्शकेभ्यः पंचायतेभ्यः मान्यता प्रदानाय तेषां प्रोत्साहनाय च राष्ट्रिय पंचायत पुरस्कारान् प्रदत्तवान्। असौ प्रतिपादितवान् यत् भारतस्य ग्रामाणां विकासेन एव भारतस्य द्रुतगत्या विकासः सम्भवः इति। प्रधानमंत्री नरेंद्र मोदी जम्मूकश्मीरस्य पहलगाम क्षेत्रे निर्दोष नागरिकान् लक्ष्यीकृत्य कृतम् आक्रमणं विरुध्य कठोर कार्याचरणं समाश्वासितवान्। अथ उक्तवान् यत् आक्रमणे संलिप्तेभ्यः कल्पनातीतः दण्डः प्रदास्यते। पहलगाम क्षेत्रे संजातस्य आतङ्क्याक्रमणस्य अनन्तरम् उपत्यकायां सेनया कठोर कार्याचरणं विधीयमानमस्ति। एतदनु आतङ्कवादिनाम् आवासाः विस्फोटद्वारा ध्वस्तीक्रियमाणाः सन्ति। तत्रैव केन्द्रप्रशासनेन भारत-पाकिस्तान मध्ये समाचरितः सिन्धुजलसन्धिः स्थगितः। तावत् प्रकरणे आचरितस्य उपवेशनस्य अनन्तरं जलशक्तिमन्त्री CR पाटिलः उक्तवान् यत् भारतेन सिन्धुजलसन्धिरोध पुरस्सरं पाकिस्तानदेशाय जलकणमपि नैव प्रदास्यते। एप्रिल मासस्य 22 दिनाङ्के पहलगाम क्षेत्रे आतङ्कवादिभिः 26 पर्यटकाः हताः आसन्। निर्दोष पर्यटकान् आलक्ष्य सञ्जातं कुत्सितम् आक्रमणम् एतत् संयुक्तराज्य अमेरिका, ब्रिटेन, इटली, यूरोप, इस्राएल, श्रीलङ्का, नेपालादिभिः अनेकैः देशैः भृशं विनिन्दितम्।
संयुक्त राष्ट्र सुरक्षा परिषदा अपि जम्मूकश्मीरस्य पहलगाम क्षेत्रे जातम् आतंकवाद्याक्रमणं विनिन्दितम्। अथ आतंकवादः अन्ताराष्ट्रिय शान्ति सुरक्षायै गम्भीरः प्रतिपादितः। तावत् परिषदा कुकृत्ये संलिप्तान् विरुध्य कार्याचरणस्य आवश्यकता सबलं प्रतिपादिता। संयुक्त राष्ट्र प्रवक्त्रा भारत प्रशासनं पाकिस्तान प्रशासनं च संयम सन्धारणाय आग्रहः कृतः। रोमन कैथोलिक चर्च इत्येतस्य प्रमुखस्य पोप फ्रांसिस इत्येतस्य विधिविधानपुरस्सरम् अन्तिमसंस्कारः रोम स्थलस्य सेंट मेरी मेजर बेसिलिका इत्यत्र स्थले सम्पन्नः। अत्रान्तरे भारतपक्षतः राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अथ अनेके राष्ट्राध्यक्षाः प्रतिनिधयः च दिवंगताय पोप फ्रांसिस इत्येतस्मै श्रद्धाञ्जलिं प्रदत्तवन्तः। एप्रिल मासस्य 30तम दिनाङ्कतः नाम अक्षय तृतीया तिथितः चतुर्धाम यात्रानुष्ठानं समारब्धं स्यात्। बद्रीनाथ केदारनाथ मन्दिर समित्यनुसारेण केदारनाथ धाम्नः द्वारं मे मासस्य 2 दिनाङ्के अथ बद्रीनाथ धाम द्वारं मे मासस्य 4 दिनाङ्के उद्घाटिते भविष्यतः। वीक्षकाः, जीवने यदपि आचरितं भवति तत्सर्वमपि कलाकौशलेन एव सिद्धं भवति। विविध विद्यार्जन कला स्यात्, अभिनय कला वा, संगीत कला स्यात्, शिल्पकला वा। आम्, सकले अपि जीवने आचर्यमाणानां कलानां वैविध्यं निध्याय एव तु कलाधृतं कलाख्यापकं वा विशालं नाट्यशास्त्रं प्रणीतं महर्षिणा भरतमुनिना। वीक्षकाः, एतस्य एव नाट्यशास्त्र ग्रन्थस्य सार्वकालिकी प्रासंगिकता साम्प्रतम् अपि प्रसार्यमाणा अस्ति। तावत् अद्य नाट्यशास्त्र ग्रन्थस्य महनीयता विषये एव आधृतः अस्ति अद्यतनः वृत्तविशेषः। अत्र हि अवधारयन्तु। सकल भारतीय कलानां शास्त्रीय कोशत्वेन ख्यापितं भरतमुनि प्रणीतं नाट्यशास्त्रम् आदिकालतः एव भारतीय शास्त्र परम्परायां मानव मनोविज्ञानाध्ययन दृष्ट्या अद्भुतं महत्त्वं सन्धत्ते। नाट्य नृत्य नृत्यकलादिभिः शब्दैः वर्णितायाः कलायाः सौन्दर्यं दृश्यश्रव्येति विधाद्वये रचितं वैज्ञानिकं काव्यवैविध्यं समाजसमक्षम् उपस्थापयितुम् उत्कृष्टशास्त्रत्वेन प्रणीते नाट्यशास्त्रे संसारगतं सकलकलाशास्त्रं सकलमपि ज्ञानं समाविष्टमस्ति इति इत्थं स्वयमेव प्रतिपादयति महर्षिः भरतमुनिः। चतुर्भ्यः वेदेभ्यः विषयान् आधृत्य इदं नाट्यशास्त्रं वर्णितम्, अपि च समग्रं लोकजीवनम् अत्र उपस्थापितं वर्तते। अतः इदं नाट्यं पञ्चमवेदत्वेन प्रथितम्। अस्य पठनेन धर्म, अर्थ, काम, मोक्ष उपदेशादीनाम् उपलब्धिः संभवति। न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला नासौ योगो न तत्कर्म नाट्येऽस्मिन् यन्न दृश्यते। काव्यस्य चतुर्विधाभिनय समाहितेन रसालंकार रीत्यादि तत्त्वपुरस्सरं लोकस्य सुख दुःखादि भावानाम् अभिनयद्वारा विशद विवेचन प्रस्तुति समन्वितेन नाट्यशास्त्र ग्रन्थेन भारतीया समुन्नत कला सदैव अस्ति समादृता। लोकजीवनस्य उपरि अत्यन्तं प्रभावोत्पादकतया इदं नाट्यशास्त्रं सम्प्रति यूनेस्को द्वारा दुर्लभ ग्रन्थरूपेण गृहीतं वर्तते। प्राचीन सभ्यता संस्कृति संबद्धां जीवनगतां विविध कला समन्वितां सकलामपि ज्ञान सामग्रीं संगीत नाटकाभिनय पुरस्सरम् अस्माकं समक्षम् उपस्थापयता साम्प्रतमपि प्रासंगिकतां भजमानेन नाट्यशास्त्रेण सम्पूर्णे अपि विश्वे भारतस्य मानः तदा भूयोऽपि वर्धितः यदा एतस्य विशाल ग्रन्थस्य समावेशः सद्य एव यूनेस्को इत्येतस्मिन् मेमोरी ऑफ द वर्ल्ड रजिस्टर्ड इत्याख्ये अभिलेखे सञ्जातः, येन साम्प्रतं भारतीय प्राचीन सौन्दर्य संस्कृतिगतः
नाट्यशास्त्रग्रन्थः एषः संरक्षितः सन् सकलमपि विश्वं लाभान्वितं करिष्यति इति भारतीयानां सनातनसंस्कृत्यवलम्बिनां कृते अस्ति अत्यन्तं गौरवास्पदम्। लता वसिष्ठः, वार्तावलीवृत्तं, डीडी न्यूज़। वस्तुतः शक्ति समृद्ध्यर्थं भावानाम् अभिव्यक्त्यर्थं जीवने रसमाधुर्य संभरणार्थं महतीं भूमिकां निभालयन्ति नाट्यशास्त्रोक्ताः कलाः, अत्र नास्ति सन्देहः। अतः नाट्यशास्त्रम् अधिकृत्य कलाप्रशंसकैः विद्वद्भिः देशविदेशेषु अनेकविधानि अनुसन्धानकार्याणि सम्पाद्यन्ते। एतेषु एव नाट्यशास्त्रविशेषज्ञेषु अन्यतमा अस्ति डॉक्टर संध्या पुरेचा वर्या। या हि खलु अद्य तृतीया प्रभागे विशिष्टं संवादं कर्तुम् अस्माभिः सविशेषं समाहूता अस्ति। अतिथिवर्या सह संवादं साधयति अस्माकं सहयोगी डॉक्टर नारायण दत्त मिश्रः। नमो नमः दर्शकाः। अद्य अस्मत्समक्षं राजते तत्र कश्चन विशिष्टः अतिथिः नाम डॉक्टर संध्या पुरेचा वर्या, या संगीतनाटक अकादम्याः तत्र अध्यक्षं निर्वहति। साम्प्रतं वस्तुतः भवन्तः जानन्ति एव यत् यूनेस्को इत्येतया संस्थया नाट्यशास्त्रस्य नाम या कीर्तिः अस्ति सा सर्वतः स्वीकृता अस्ति। तर्हि अद्यतनः साक्षात्कारविशेषः अपि एतेन विषयेण एव सम्बद्धः। मान्ये अत्र भवतः वार्तावल्याः साक्षात्कारक्रमे स्वागतं, नमस्कारः च। नमो नमः। साधारणतः ये कलाकाराः भवन्ति नाम सङ्गीतप्रेमिणः, गीतप्रेमिणः, नृत्यप्रेमिणः वा, ते सर्वथा संस्कृतेन सम्बद्धाः न भवन्ति, परन्तु भवती तु कलया अपि नाम कलाभिः सम्बद्धा अस्ति। अथ नाट्यशास्त्रविषये भवत्या PhD विद्यावारिधिः इत्यपि तत्र अर्जितः अस्ति। नाट्यशास्त्र अध्ययनम् अत्यन्तं महत्वपूर्णं, संस्कृत अध्ययनम् अत्यन्तं महत्वपूर्णम् अस्ति, च प्रासङ्गिकं च अस्ति। मम गुरु he was absolutely sure that I have to do Sanskrit, and not only Sanskrit, not to Sanskritam, but Grantha Natyashastra, because Natyashastra Grantha इति नाट्यकला एवं न दर्शयति, अपि तु गीत वादन साइकोलॉजी सोशियोलॉजी भूगोल गणित सम्यक् समावेशं करोमि. And therefore, I think any artist in the world, especially Indian artist who wants to do any art forms, needs to know the Sanskrit and needs to know the Natya Shastra. This is what I've learned from the age of 7, and I'm still doing the same and following the same. वस्तुतः अभिनयस्य अनेके प्रकाराः नाट्यशास्त्रादिषु ग्रन्थेषु वर्णिताः सन्ति, परन्तु भारतीयरङ्गमञ्चे, वैश्विके रङ्गमञ्चे वा आधुनिके परिदृश्ये वा तेषाम् अभिनयानां तत्र प्रासङ्गिकता नास्ति इति आक्षेपः भवति। एतस्य उत्तरं किम्? नाट्यशास्त्रे अभिनयस्य 4 प्रकाराः वर्णिताः, आंगिक, वाचिक, आहार्य, सात्विक। 2 और हैं, सामान्य अभिनय और चित्राभिनय, 24वें अध्याय में लिखे हुए। और ये सभी आज के युग में हम आंगिक अंग का प्रयोग करते, वाचिक शायद प्रकार करने की पेशकश अलग हो गई होगी, या तो मॉडर्न वे से उसको हम, तो मॉडर्निटी और क्रिएटिविटी और इनोवेटिव, ये तीनों चीज़ों का भारत पूरा परमिशन देता है। आकृत्या चेष्टया चिन्है जात्या विज्ञाय वस्तुतः स्वयं वितर्क कर्तव्यात् नृत्याभिनयं प्रति हस्ताभिनयन प्रति नाट्याभिनयनं प्रति। आकृति, चेष्टा, चिन्ह, जाति, मतलब आप उसकी आकृति देखिए, आप उसकी चेष्टा देखिए, गतिविधियाँ देखिए। चिन्ह मतलब स्पेसिफिक जो चिन्ह है वो देखिए, हाव, आकृति, चेष्टा, चिन्ह। जात्या उसकी जाति, स्पीसीज है, मतलब प्राणी वर्ग में है, पक्षी वर्ग में है, मनुष्य वर्ग में, राक्षस वर्ग में, गंधर्व वर्ग में, कौन से वर्ग में है, वो आप उसकी जाति देख ली। और कथा वस्तु, यानी आप उस कथा वस्तु के हिसाब से वो सब चीज़ें देख लीजिए, और स्वयं तर्क वितर्क करके आप अपना आधुनिक हस्त विक्षेप, आधुनिक पाद विक्षेप, आधुनिकता उसमें ला सकते हो।
आपके समय में जो आपको जरूरी है, जो जरूरी लगता है, उसको आप क्रिएट कर सकते हो। जितना नाट्यशास्त्र पहले का काल में फॉलो होता था, उससे अधिक शायद आज हम कर रहे हैं, क्योंकि वो क्रिएटिविटी इनोवेशन की परमिशन देते हैं। वस्तुतः नाम अन्याः याः कलाः सन्ति तासाम् अपि समासां कलानां वस्तुतः तत्र प्रतिपादकं तत्र शास्त्रमस्ति नाट्यशास्त्रम्। एतस्य प्रतिपादनं कथं कर्तुं शक्यते? नाट्यशास्त्र के पहले फर्स्ट अध्याय, न तत् ज्ञानं न तत् शिल्पं न सा कला न सा विद्या। सो आई थिंक देर इज नथिंग विच इज नॉट connected to Natya. So how it is connected to Natya? Each chapter, if you go chapter wise, the first chapter talks about the Adhyatma, the second chapter talks about the Puja Vidhi, Ranga Puja Vidhi, Ranga Mancha. The third chapter is a Ranga Mancha, is a sculpture, and the how to create the Ranga Mandapa is there. The fourth chapter, which is talking about the Karanas, is the body languages, the Nritya part of it. So the Natya Shastra is always formed in micro to macro. Now if I say Angika Abhinay, if I say the Shiro Veda, Drushti Veda, Griva Veda, these are all scientific Vedas given in the science. Even when you go to the doctor, if you have a spondylitis problem, he will tell you to do some movement of the neck or the head. What is that? That is our Shiro Veda. If you have got a specs, and if you go to the doctor for the eye specialist, he will tell you to do eye exercises. What is this? This is given in the Natya Shastra. This is a science. So you cannot run away from saying that science is different, mathematics is different, dance is different, drama is different. So I feel that what 64 kalas which we were talking previously in our list of the 64 kalas, all are part and parcel of Natya Shastra. PhD इति अस्ति, विद्यावारिधिः अपि अत्र भवति अस्ति। तर्हि तत्र कः पक्षः नाट्यशास्त्रे यः वर्णितः तत्र भवत्यै अधिकं रोचते, यत् विशिष्टः नाम पक्षः एषः नाट्यशास्त्रस्य? रस भाव अभिनय धर्मी वृत्ति प्रवृत्तयः सिद्धिस्वरास्तथा आतोद्यम गानम रंगश्च संग्रह. So the whole Natya Shastra is divided only into this one shlok. Rasa chapter, Bhava, Abhinaya, all four Abhinayas, Dharmi, Vritti, Pravrutti, two Siddhis, Daivi Siddhi, Manushi Siddhi, Swara, all the music chapter, Atodya, all four types of chapters of Sushira, Ghana, Avanadya, Tar. Those are the four chapters of Avan. And Siddhi, Swara, Tatha, Atodya, Ganam, Gayan, the types of Dhruva Gana, and Ranga Mancha. Beyond that, there is nothing in the Natya Shastra. नाट्यशास्त्रे ये वर्णिताः विषयाः ते प्राक्कालिकाः न सन्ति इति भवत्या तु तत्र सर्वत्र विज्ञापितमेव पूर्वं, परन्तु तथापि रङ्गमञ्चादिषु तेषां तत्र कलादीनां कथमिव प्रविधेः आगमने सति तत्र अवरोधः उत्पन्नः वा अथवा किमपि काठिन्यम् अनुभूतं वा? आधुनिक युग में हम उसका संतुलन कैसे बनाएं, हम उसको कैसे ग्रहण करते हैं, बिकॉज हमारी ग्रहण शक्ति कम हो गई है. When we translate our Shastra, we do not translate it the way everybody translate it in their own way. जो पुरातन विचार के हैं वो बोलते हैं यही ठीक है, अर्वाचीन विचार वाले बोलते हैं कि ये बोल रहे हैं वो गलत है. So I feel here the आधुनिकता is in your mind, it is in your heart and it is in your विचार. सो आचार विचार को अगर हम अपने ही शास्त्रों को आधुनिक रूप में देखने जाएं तो वो बिल्कुल नाट्य शास्त्र बिल्कुल उसमें फिट बैठता है. साहित्य अकादमी नाम्नी या संस्था अस्ति, तत्र संस्कृतस्य कृते तत्र प्रभावः दरीदृश्यते, नाम पुरस्काराः दीयन्ते. सङ्गीतनाटक अकादम्यां संस्कृतस्य कृते नाम कीदृशः पुरस्कारः सृष्टः वा? मी बीइंग द संस्कृत साधक and performing arts, I am awarded. So it is very open. It is not restricted only to Sanskrit. I will call it any regional language. If a person is working on the performing art with any regional language, along with their own performing arts, are open for the overall contribution award.
सैद्धान्तिकरूपेण एव कश्चन तत्र ग्रन्थं लिखति नाट्यशास्त्रे, तर्हि तस्य कृते अत्र पुरस्कारस्य नास्ति बट वी कैन स्टिल वी कैन थिंक ऑफ इट. यस. मम अन्तिमः प्रश्नः यत् नाम जगति नाम नाट्यशास्त्रं प्रति इदानीं रुचिः वर्धिता अस्ति, तर्हि जगत् कृते अथवा ये आधुनिकाः युवानः सन्ति तेभ्यः भवत्याः कः सन्देशः स्यात् यत् नाट्यशास्त्रस्य अध्ययनं नाम एवं विधं तत्र विधातव्यं? यः पठति, लिखति, पश्यति, परिपृच्छति, पंडितान् उपाश्रयति, तस्य दिवाकरकिरणै नीलनलिनीदलम् इव विकास्यते बुद्धिः. आपकी बुद्धि का विकास करने के लिए आपको पढ़ना चाहिए, लिखना चाहिए, देखना चाहिए, पंडितों के साथ रहना चाहिए और प्रश्न पूछने चाहिए. अगर ये सब करते रहेंगे तो नाट्य शास्त्र कहो या कोई भी शास्त्र कहो, जो भी कलाएं आप कर रहे हो उसमें आप डेफिनेटली कुछ न कुछ तो लेके ही जाओगे, कुछ न कुछ करके जाओगे. और डेफिनेटली शास्त्र और संप्रदाय के साथ गुरु का आशीर्वाद होना बहुत ही ज़रूरी है. सो आप अपने गुरु को बनाए रखिए, अपने गुरु कोई ऐसे गुरु को रखिए साथ में कि जो आपको ज्ञान देता रहे. बहुशः धन्यवादाः. मन्ये अस्मदीयाः ये दर्शकाः सन्ति ते नाम कृतकृत्याः अनुभवेयुः यत् कथं सैद्धान्तिकं ज्ञानं प्रायोगिकं ज्ञानम् उपकरोति इति. तर्हि भवत्याः व्यक्तित्वं तथाविधं तत्र सर्वान् तत्र उपकुर्यात् इति अहं मन्ये. अत्र भवती वार्तावल्यै तत्र समयं प्रदत्तवती, तदर्थम् अहं बहुशः तत्र धन्यवादान् समर्पयामि भवत्यै. धन्यवाद. नाट्यशास्त्र विषयकः ज्ञानप्रबोधकः आसीत् साक्षात्कार विशेषः एषः. अस्तु, कलाविशेषाय समर्पिते अद्यतने अंके साम्प्रतं समयः समापन्नः सुमधुरस्वर समन्वितायाः संगीतप्रस्तुतेः. तावत् संगीतनिर्झरीक्रमे एतस्मिन् निमग्नाः भवन्तु, कर्णप्रियं संगीतं च शृण्वन्तु. संगीते सर्वथा मग्नाः प्रियाः समीक्षकाः. कलाधारितः अद्यतनः कार्यक्रमः इदानीम् अत्रैव अवसानं संकेतयति. अवसानात् प्राक् परं कार्यक्रमस्य विषये भवतां प्रतिक्रियाः प्राप्तुं निवेदयामः. निजप्रतिक्रिया प्रेषणार्थम् अधोलिखितं संकेतं समाश्रयन्तु भवन्तः. अग्रिमे सप्ताहे नवाङ्कम् आदाय पुनः मेलिष्यामः. तावत् सर्वविधां कलां समाश्रित्य कुशलत्वं, सौन्दर्यं, चित्ताह्लादकत्वं च समनुभवन्तु भवन्तः. यतोहि चित्ते प्रसन्ने भुवनं प्रसन्नं, चित्ते विषण्णे भुवनं विषण्णम्. अतोभिलाषो यदि ते सुखे स्यात् चित्तप्रसादे प्रथमं यतस्व. नमो नमः.